नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। बेङ्गलूरुनगरे प्रमुख पञ्चनक्षत्रनिवासस्थानेषु भक्ष्यसुरक्षा कर्मकरैः कृतायां परिशोधनायां पुराणभक्ष्यवस्तूनि न्यग्रहन् अवकरमांसानि उपयोगशून्यानि शाकानि उपयोज्यम् अवधितानि क्षीरोत्पन्नानि च निगृहीतवस्तूनां मध्ये सन्ति। तानि च अत्यन्तं मलिनपरिसरे एव निक्षिप्तानि सन्ति। भक्ष्यवस्तूनि स्खालित्यमुद्रणानि च अपश्यन्। ललित अशोक नाम पञ्चनक्षत्रनिवासस्थानस्य पाकशालायां 670 किलो अवकरमांसानि 200 किलो क्षयशाकानि 32 लिटर् मलिनानि क्षीरानि च न्यग्रहन्। शाङ्ग्लिग्राम पञ्चनक्षत्र विश्रमालय पाकशालायां 15 किलो अवकरमांसं, 4 सीसन्स् होटेल् पाकशालायां 10 किलो अवकरमांसानि क्षयशाकानि च भक्ष्यसुरक्षा विभागः न्यग्रहीत्। बेङ्गलूरु विवन्दा होटेल् पाकशालायां कालावधिम् अतिक्रान्तानि 15 किलो बेकरी उत्पन्नानि, यशवन्तपुर ताज होटेल् भक्ष्यशालायां 270 किलो अवकरमांसानि, मलिनानि शाकानि क्षीरानि च भक्ष्यसुरक्षा विभागाः न्यग्रहन्। 30 भक्ष्यसुरक्षाकर्मकराः एव सुरक्षामानदण्डानि उपयोगक्षमतानिर्णयाः च पालयन्ति इति व्यवहारे सर्वकारस्य कर्शननिर्देशद्वारा परिशोधनां कृतवन्तः सन्ति। पश्चिमबङ्गाल् राज्ये आपत्काले कारागारे बन्धनं कृतानां 25,300 जनानां 10,000 रूप्यकाणि विरमितधनं प्रख्याप्य पश्चिमबङ्गाल् सुवेन्दु सर्वकारः जनायत्तार्थं यत्नं कृतानां जनानाम् एतत् धनवितरणम् अभिमानरूपेण एव करोति इति सः प्रास्तौत्। पश्चिमबङ्गसेनानी इति नाम्ना ज्ञातायाम् अस्यां पद्धत्याम् आपत्काले कृतं सेवनं महनीयमस्ति तथा ते धीरयोद्धाश्च भवन्ति इति सः प्रस्तौति स्म। धन्यवादः।